शारीरकविमर्शः इति यश्च ग्रन्थः ब्रह्म विज्ञानम् अधिकृत्य प्रवर्तते श्रीमताम् ओझावर्याणां तत्र अयं कश्चन अंशः ब्रह्ममीमांसा प्रवृत्तिनिमित्तम् इति। तत्र 12 विषयाः वर्तन्ते। 12 उपशीर्षकरूपे वस्तुतः एकैकं शीर्षकम् अधिकृत्य संवत्सरं यावत् अत्र अस्माभिः चर्चयितुं शक्यते। तावान् विचारः तैः कल्पितः। तथापि किञ्चिदिव स्पृष्ट्वा यथा गंगाम् उपसेव्य प्रोक्षणेन वयं तृप्ताः स्मः, न हि स्नानार्थं गन्तुकामाः स्मः, तथैव ईषदिव स्पृष्ट्वा अस्माकं वाचं सभाजयामि। तत्र ब्रह्ममीमांसायाः प्रवृत्तिनिमित्तं किमस्ति, अर्थात् ब्रह्ममीमांसायाः आरम्भः किमर्थम् इति विचारार्थम् अयम् अध्यायः प्रवर्तते। तस्मिन् ग्रन्थे शारीरिकविमर्शाख्ये ग्रन्थे तत्र उपशीर्षकाणि 12 वर्तन्ते। तत्र प्रथमं शीर्षकम् एकैकस्य किञ्चित् संक्षेपरूपेण निवेदयितुं प्रयते अहम्। तत्र प्रथमतः भवति मीमांसाशास्त्रारम्भावश्यकता, अर्थात् मीमांसाशास्त्रस्य आरम्भस्य आवश्यकत्वं किम्। अत्र मीमांसाशास्त्रम् इति यत् उल्लिखितमस्ति तत् ब्रह्ममीमांसा इति अवधेयम् अस्माभिः। तत्र 12 कल्पाः अत्र उक्ताः सन्ति। किमर्थम् आरम्भणीयम् इदं मीमांसाशास्त्रम् इति। प्रथमतः प्रतिज्ञा क्रियते अवश्यम् आरम्भणीयम् इति। तत्र आचार्यैः उच्यते अथातो ब्रह्मजिज्ञासा इति मीमांसाशास्त्रस्य प्रारम्भः। तदनन्तरं जन्माद्यस्य यतः इति सूत्रं विद्यते। प्रथमसूत्रस्य तात्पर्यं संक्षेपेण ब्रह्मविचारः कर्तव्यः, अवश्यं कर्तव्यः इति। किं तद् ब्रह्म यच्च जिज्ञास्यम् इति प्रश्ने सति जन्माद्यस्य यतः इत्यनेन सूत्रेण तत्र जन्मादि हेतुः जन्मादि सृष्टि, तत्र जन्माद्यस्य यतः इत्यनेन सृष्टिस्थितिलय कर्ता ब्रह्म इति। तच्च ब्रह्म कीदृशः इति चेत् तत् एते तथा उल्लिखन्ति आत्मा एव। कथमिति चेत् तत्र श्रुतिवाक्यम् उदाह्रियते उक्तं ब्रह्म साम तदेतत्रयम् तदेकमयम् आत्मा, आत्मा एकः सन्ने एतत्रयम् इति। तत्र आत्मा एव तत्र ब्रह्म शब्दार्थः। तथा च अथातो ब्रह्मजिज्ञासा इति चेत् अथातः आत्मविचारः कर्तव्यः इति अत्र आपतति।
अयमेव निर्णयः। इतः परं यदि एवम् आत्मविचारः एव शारीरिकशास्त्रस्य उद्देश्यं यदि भवति चेत् तत्र काचन शंका उदीयात्। कथम् इति चेत् ततः परं सा च शंका तैरेव निरूप्यते। किमर्थम् आत्मनः विचारार्थम् आत्मनिरूपणार्थम् इदं शास्त्रं प्रवर्तते। यतः पूर्वमेव अन्येषु शास्त्रेषु आत्मनिरूपणं कृतमस्ति। अन्येषु शास्त्रेषु कृतमस्ति इत्यत्र एतैः कश्चन नवीनः कल्पः स्वीकृतः। किं नाम पंच आत्मनिरूपणशास्त्राणि इति एतैरेव तथा उच्यते। नाम पंच आत्मनिरूपणशास्त्राणि विद्यन्ते यत्र च आत्मनिरूपणं पूर्वमेव कृतमस्ति। कानि च तानि पंचशास्त्राणि आत्मनिरूपणपराणि इति चेत् तत्र वेदः, उपनिषदः, दर्शनानि, मीमांसा, गीता इति पंच ते एवं गणयन्ति। तत्रैव तैरेव एवं तत्र एतेषां पञ्चानां वर्गद्वयेन गणनमपि कृतमस्ति। यथा श्रुतिस्मृतयः नाम वेदोपनिषदः तु श्रुतयः, वेदश्च उपनिषदश्च श्रुतिवर्गे भवति। एवं दर्शनानि, मीमांसा, गीता इति यत् त्रयं वर्तते आत्मनिरूपणपरं तत् स्मृतिवर्गे भवति। यदि च श्रुतेः स्मृतेश्च प्रामाण्यम् अस्माभिः सनातनैः यदि साधितम् अस्ति तर्हि आत्मपदार्थे संशयेव न उदेति। किमर्थं ब्रह्ममीमांसा शास्त्रारम्भः इति तत्र आशंका। तदनन्तरं तथा न तत्र अर्थात् ब्रह्मजिज्ञासा उन्मादसहितः इत्यत्र उभयत्रापि तत्र प्रतिज्ञा परेण सूत्रद्वयेन मीमांसा विचारः कर्तव्यः। स च विचारः ब्रह्मपरः स्यात् इति साधितं। परन्तु अयं यः ब्रह्मपदार्थः स च आत्म विषयक एव भवति। नाम ब्रह्मशब्दस्य अर्थः आत्मैव इति अस्माभिः ज्ञातव्यं भवति। अपि च इदं ब्रह्म शास्त्रयोनित्वात् इति सूत्रानुसारं शास्त्रैकसमधिगम्यम् इति अर्थात् शास्त्रप्रमाणकम् इति यद् उच्यते तच्च शास्त्रं वेदः। वेदात् शास्त्रं परं नास्ति अथवा वेदशास्त्रात् परं नास्ति। प्रमाणमपि तत्र विद्यते। अतः ब्रह्मपदार्थः वेदः। तत्र अन्यत्र श्रुतिरपि तथा विद्यते। ब्रह्म प्रावादिष्म तन्नो माहासीत् इति तत्र ब्रह्मशब्दः सा
साक्षात् च अत्र किं कर्तव्यं शास्त्रार्थनिर्णयसहकारेणैव आत्मनिर्णयः अवश्यं कर्तव्यः। आत्मनिर्णयः नाम आत्मतत्त्वनिर्णयः अवश्यं कर्तव्यः इति। तदनन्तरम् एतेषां पुनः शङ्का एवं विद्यते, वेदान्त उपनिषद् दर्शनशास्त्रैः आत्मनः निरूपणं पूर्वमेव कृतमिति कृत्वा पुनः अत्र पृष्ठपेषणमेव स्यात् इति। पुनर्निरूपणं पृष्ठपेषणम् इति। तथा न पृष्ठपेषणस्य समाधानम् एवं क्रियते। यद्यपि वेदे वेदान्ते अन्यत्र वा आत्मनिरूपणं कृतं स्यात्, परन्तु वेदे उपनिषत्सु च यश्च आत्मा महर्षिभिः प्रत्यक्षीकृतः स एव आत्मा, अर्थात् तदेव तत्त्वम् अत्र मीमांसनेन शारीरकशास्त्रे दृढीक्रियते। तत्र च प्रमाणम् एवं भवति। श्रुतिरेव एवं कथयति, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति। या च श्रुतिः श्रवणानन्तरं मननं बोधयति, अतः तच्च मननं विचारपर्यायं भवति इति कृत्वा तत् स्थाने अत्र विचारशास्त्रम् अवश्यम् अस्माभिः कर्तव्यम् इति कृत्वा आत्मविचारः कर्तव्यः इति भवति। तथापि पुनः शङ्का उदेति। तत्र श्रुतौ अथवा स्मृतौ वा यच्च आत्मनिरूपणं कृतमस्ति तदेव अत्र विचाररूपेण यदि दृढीक्रियते तत् न साधु भवितुमर्हति। कुत इति चेत् श्रुतिषु परस्पर विरोधाभासः दृश्यते। अत्र मधुसूदनवर्यैः तथा प्रयासः कृतः, वस्तुतः ते नमस्याः, अस्माभिः तादृशः प्रयासः कृतः। तत्र केवलं बहूनि उदाहरणानि तैः दत्तानि, तथापि ईषदिव स्पृशामि। तत्र प्रथमतः शङ्का किमस्ति? श्रुतिषु विरोधाभासाः दृश्यन्ते। नाम तत्र तात्पर्यं किम्? आत्मैव जगत्कर्ता अथवा आत्मैव विचारणीयः, आत्मैव सर्वम् अथवा ब्रह्मैव सर्वम् इति अस्माभिः वक्तुं न शक्यते। कुत इति चेत् विधुन्दद्राणकं सपने बहूनाम् इवानकं सन्तं फलितो जगार देवस्य पश्य काव्यं महित्वा व्यामवारसह्यः समान्न इति या श्रुतिः विद्यते तत्र स्थावरजङ्गमादिकं सर्वं दैवाधीनम् इति उक्तमस्ति, न तु ब्रह्माधीनम् इति उक्तमस्ति। एवम् अन्यत्र रजोधीनम् इति श्रुतिः तत्र वियस्तस्तम्भ षडिमा रजांसि अजस्य रूपे किमपि स्विदेकम्। अर्थात् ऋषि पितृ देव असुर गंधर्व मनुष्यरूपाः ये षट् कल्पाः लोके विद्यन्ते तेषु विद्यमानः यः भेदः तस्य भेदस्य निमित्तं रजः।
अतः रज एव कारणम् इति। रज एव कारणम् इति न तु आत्मभावात् आत्मापि अनीशः इति श्वेताश्वतर उपनिषत् अमुमेवर्थं दृढयति। अर्थात् आत्मा सर्वकर्ता न, नाम रजः अथवा प्रकृतिगुणाः इत्येव भवति इति। अपि च अन्यत्र आप एव इदमग्र आसुः इत्याद्यः श्रुतयः तत्र अपां विश्वकारणत्वं बोधयन्ति। तथा च आपः सर्वकारणम् इति। अन्यत्र वागेव इदं सर्वम् इति उक्त्वा वाक्तत्वं यदस्ति तदेव तत्त्वं विश्वकारणम् इति। एवम् अन्यदपि अनेजदेकं मनसोजवीयः नैनद्देवाः आप्नुवन् पूर्वमर्षत् तद्धावतः अन्यान् अत्येति तिष्ठत् तस्मिन्नपः मातरिश्वा दधाति इत्यत्र व्योम्नः कर्तृत्वम् अथवा कारणत्वं तत्र उक्तमस्ति। अयं कश्चन विरोधः। अपि च असच्च सच्च परमे व्योमन् दक्षस्य जन्मन्नदितेरुपस्थे अग्निरिहिनः प्रथमजारतस्य पूर्व आयुनि वृषभश्च धेनुः इत्यत्र सत् असत् सदसत् रूपं तत्त्वत्रयमेव विश्वहेतुः इति स्पष्टं तत्र निगद्यते। अपि च सप्तमः विरोधाभासः एवं भवति। अमृतं मृत्युः इति तत्त्वद्वयमेव विश्वकल्याणस्य हेतुः विश्वस्य मूलं भवति इति अमृतं मृत्युरिति। अन्तरं मृत्योः अमृतं मृत्यौ अमृतमाहितं मृत्युर्विवस्वन्तं वस्ते मृत्योरात्मा विवस्वति इति शतपथ श्रुतिम् उदाहृत्य अत्र आशङ्कते यत् अमृतं मृत्युरिति द्वयमेतत् विश्वस्य मूलम् इति। तदनन्तरं तत्र अस्माकं संशय एव वर्तते कः कर्ता इति। कुतः तत्र गीता एव तत्र प्रमाणं। तत्र श्रुतिरपि वर्तते निहारे न प्रावृता जल्प्या चासुतृप उक्थशासश्चरन्ति। नाम वयं तत्र जल्पमेव कुर्मः। किं कारणं किं वा कार्यम् इत्यत्र तत्र निश्शङ्कम् एकं तत्त्वम् अप्राप्य जल्पमेव कुर्वन्तः वयं स्मः इति श्रुतिः कथयति। तदेव गीतावचनमपि दृढयति। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवच्च एनम् अन्यः शृणोति। आश्चर्यवत् वदति तथैव चान्यः श्रुत्वाप्येनं वेद न चैव कश्चित् इति। गीतापि तथैव। तथा च एतादृशैः नवभिः अष्टभिः कल्पैः एवं साधितम् अत्र आत्मतत्त्वविचारे श्रुति साधिते आत्मतत्त्वविचारे विरोधाभासाः श्रुतावेव विद्यन्ते इति। अपि च तदनन्तरं ब्रह्म सामान्यस्य विश्वजनकत्व आख्यानम् इति कृत्वा तृतीयः कल्पः। तत्र ब्रह्मवनं ब्रह्मसवृक्ष आस यतो द्यावा पृथिवी निष्ठचक्षुः मनीषिणो मनसा बिभ्रवीविवः ब्रह्माध्यतिष्ठद्भुवनानि धारयन्ने
इति ब्रह्मत एव विश्वं तु सृष्टम् इति एकत्र विद्यते। एवं तथा च ब्रह्म विश्वजनकम् इति अन्यत्र अत्रापि प्रायः 8 कल्पाः एतैः निरूपिताः। यतो वा इमानि भूतानि जायन्ते इत्यत्र तद्ब्रह्म इति विजिज्ञासस्व इति ब्रह्मैव कारणम् इति एतादृशं ब्रह्म बोधकं यानि च ब्रह्मबोधकं पदं यत्र कुत्रापि विद्यते चेत् तत्सर्वं क्रोडयित्वा अत्र निरूपितमस्ति। अतः कुत्रचित् ब्रह्मैव विश्वकारणम् इति उक्तमस्ति इति। अन्यत्र तत्र ब्रह्म सामान्यस्य विश्वाधारत्वाख्यानम् अर्थात् ब्रह्मैवेदम् अमृतं पुरस्तात् ब्रह्म पश्चात् दक्षिणतश्च उत्तरेण अधश्चोर्ध्वं प्रसुतास्तस्य शाखाः सर्वानुभूः सर्वमत्राविवेश इति मुण्डकं वचनं भवति। तत्र ब्रह्मण्येव इदं समस्तं विश्वं प्रतिष्ठितमिति ब्रह्म सामान्यस्य विश्वाधारत्वम् उक्तमस्ति। एवं ब्रह्म सामान्यस्य विश्व अधिष्ठातृत्वरूपेण कानिचन वेदवाक्यानि विद्यन्ते। ब्रह्म विश्वमिदं ब्रह्म सर्वं खल्विदं ब्रह्म ब्रह्मैवेदं सर्वम् इत्यादि वचनानि सन्ति। एवं च तदनन्तरम् एतादृशस्य विश्वकारणत्वं न अत्यन्तम् उपपन्नं भवति। कुत इति चेत् ब्रह्मणः विश्वकारणत्वं कथम् अनुपपद्यते इति चेत् कुत्रचित् विश्वाधारत्वम् उच्यते, कुत्रचित् अभिन्नत्वम् उच्यते। यत् अभिन्नं भवति तस्य आधारत्वम् आधाराधेयभावः कथं भवितुमर्हति इति नाम शङ्कितुः आशयः। एवं षष्ठः कल्पः एवं भवति। प्रजापतेः सृष्टिमूलत्वाख्यानम् अर्थात् आचार्यः क्षमां याचे। एवं प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते इत्यादीनि वचनानि तत्र प्रजापतिरेव सृष्टिकर्ता इति तत्र तादृशवचनानि तथा बोधयन्ति। अन्यत्र पूर्णं पुरुषेण सर्वं पुरुष एवेदं विश्वम् इत्यादीनि वचनानि पुरुष एव विश्वकर्ता इति तादृशानि वचनानि बोधयन्ति। कुत्रचित् अन्नमेव सृष्टिमूलम् इति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगिश्रिताः अथो अन्ने नैव जीवन्ति अथैनदपि यन्त्यन्ततः इति अन्नस्यैव कारणत्वम् उक्तमस्ति। एवं नवमः कल्पः एवं भवति। आनन्दः विज्ञानं मनः प्राणः वाक् इति पञ्चानां ब्रह्मणां सृष्टिमूलत्वं तत्र निरूपितमस्ति। तत्र अत एव विरोधाभासः उदेति। तत्र पञ्चानाम् अन्नादीनाम् अविशेषेण कारणत्व आख्याने विनिगमकं किमपि नास्ति। अतः तत्र अस्माकं संशयः तथैव तिष्ठति। अपि च कुत्रचित् ब्रह्मणः जन्यत्वमपि उक्तमस्ति। नाम कुत्र यः सर्वज्ञः सर्ववित् सर्वज्ञानमयं यस्य ज्ञानमयं तपः तस्मात् एतद् ब्रह्म नामरूपम् अन्नं च जायते इति उक्तमस्ति। तत्र ब्रह्म
न रूपम् अन्नं च जायते इति ब्रह्मणः कार्यत्वरूपेण तत्र उल्लेखः विद्यते। तादृशं यत् कार्यं भवति तत् कथं कारणं भवितुमर्हति इति। तदनन्तरम् अन्यत्र ब्रह्म वा अग्निः ब्रह्म इन्द्रः असौ वा आदित्यो ब्रह्म इत्यत्र तत्र सर्वेषु अग्न्यादिपदार्थेष्वपि ब्रह्मशब्दः बोधित इति कृत्वा तत्र ब्रह्मपदार्थः कः इति निर्णेतुं न शक्यते, अशक्यनिर्णयः इति। अपि च अतः अन्तिमः कल्पः एवं भवति, श्रुतिवाक्यानां प्रत्यक्षविरुद्धार्थत्वं विद्यते। कथम् इति चेत् एकमेव अद्वितीयं ब्रह्म इति उच्यते। तदनन्तरम् अत्र विश्वं तदेतत् नाम तदेव ब्रह्म नानारूपेण विवर्तते इति कथं भवितुमर्हति। एकस्य निर्विकारस्वरूपस्य ब्रह्मणः विकारिरूपस्य विश्वस्य कारणत्वं कथं भवितुमर्हति इति एतादृशम् उक्त्वा अन्तिमे एतेषां सर्वेषामपि तत्र समाधानम् एवं दीयते। तर्हि एतादृशैः कल्पैः ब्रह्ममीमांसाशास्त्रम् अस्माभिः न आरम्भणीयम् इति यः पूर्वपक्षः श्रुतः तस्य समाधानम् एतैः एवं क्रियते। तत्र मीमांसाशास्त्रं यद्भवति नाम विचारशास्त्रं यद्भवति तस्य मौलिकं ज्ञानं भवति श्रुतिः। सा च श्रुतिः अपौरुषेयत्वेन स्वतः प्रमाणत्वरूपेण च तस्य प्रामाण्यं सुप्रतिष्ठितं भवति। तथा च तेषु अंतर्गतेषु ज्ञानेषु विद्यमानाः याः उपनिषदः वर्तन्ते तासाम् उपनिषदां यः विषयः आत्मतत्त्वं तत्र ये च विशेषांशः यद्यपि उपनिषत्सु वेदेषु च आत्मनिरूपणं कृतमस्ति तथापि तत्र शङ्कारूपेण ये च अंशाः विद्यन्ते तेषाम् अंशानां तत्र विचारं विना अवगमः न भवितुमर्हति। तदर्थं विचारशास्त्रम् अपेक्षितं भवति। तदर्थम् अस्माभिः कदाचिदपि न उपेक्षणीयम् इति कृत्वा यथा अस्माभिः तस्मात् एतद् ब्रह्म नामरूपमन्नं च जायते इत्यत्र ब्रह्म इति प्रकृतिः उच्यते। तत् कथं ज्ञायते? तत्प्रकरणम् अनुसरामश्चेत् तदानीमेव वयम् अवगन्तुं शक्नुमः। नाम ये च विरोधाभासाः तैः उत्सापिताः तेषाम् एकैकस्य श्रुतिवचनस्य विचारशास्त्रानुसारम् अस्माभिः पर्यालोच्यते चेत् कुत्रापि विरोधः न भवितुमर्हति इति तेषां निर्णयः। एतदेव प्रवृत्तिनिमित्तम् इति कृत्वा तत्र एते मधुसूदनवर्याः तत् प्रकरणं समापयन्ति।